दक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्ण तत्पुरुषाय महासेनाय धीमहि तन्नः शण्मुखः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णधक्कुष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो ब्रह्म प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगोहर्दमे पापं दुर्वादस्तु प्राणाशिनी काण्डात् काण्डात् प्ररोहन्ते पुरुषपरे येवानो दुर्वे प्रतन सहस्रेण शतेन च या शतेन प्रतनोक्ष सहस्रेण विरोहसि तस्याष्टे देवीष्टके विदेवः विशा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा नमस्कार शिरसा धारयिष्यामि रक्षस्वमां पदे पदे राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्मः समय कामां कामकामयमख्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यमो ओं तत्सर्वं तत्पुरोत्नमः अंतस्थिरते भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं विषट्कारस्त्वं इन्द्रस्त्वं गन्धर्वस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः त्वं तदा पापोद्योतेरसामृतं ब्रह्मभूद्भवश्वरम् ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मादिपतर ब्रह्मणोदिपतर ब्रह्म शिवो मे अस्तु सदा शिवों सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते ॐ न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण न कन्निहितं गुहायां विद्याजदेतुद्यतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्था संन्यास योगाद्यतयः शुद्ध सत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परमुच्यन्ते सर्वे दह्रं विपापं परमेश्वभूतं यत्पुण्डरीकं परमध्य सत्त्वस्थं तत्रापि दह्रं गगनं विशोकस्तस्मिन् तदन्तस्तदुपासितव्यम् यो वेदादौ स्तर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनश्च यः परश्च महेश्वरः अनवश्यं बाबू मंत्रपुष्पं తీసుకుని ఇచ్చామన్నా వేసామన్నా